ध्वजं वन्दे रमानायकं वन्दे हारिकिरीटकुण्डलधरं वन्दे सुनीलद्युतिं वन्दे चापकलम्बकोज्ज्वलकरं वन्दे जगन्मङ्गलम् वन्दे पङ्क्तिरथात्मजं मम गुरुं वन्दे सदा राघवम् वन्दे शौनकगौतमाद्यभिनुतं वन्दे घनश्यामलम् वन्दे तारकपीठमध्यनिलयं वन्दे जगन्नायकम् वन्दे भक्तजनौघदेविवटपं वन्दे धनुर्वल्लभं वन्दे तत्त्वमसीति वाक्यजनकं वन्दे सदा राघवम् वन्दे सूर्यशशाङ्कलोचनयुगं वन्दे जगत्पावनं वन्दे पत्रसहस्रपद्मनिलयं वन्दे पुरारिप्रियम् वन्दे राक्षसवंशनाशनकरं वन्दे सुधाशीतलम् वन्दे देवकपीन्द्रकोटिविनुतं वन्दे सदा राघवम् वन्दे सागरगर्वभङ्गविशिखं वन्दे जगज्जीवनं वन्दे कौशिकयागरक्षणकरं वन्दे गुरुणां गुरुम् वन्दे बाणशरासनोज्ज्वलकरं वन्दे जटावल्कलम् वन्दे लक्ष्मणभूमिजान्वितमहं वन्दे सदा राघवम् वन्दे पण्डरपुण्डरीकनयनं वन्दे हंसबिम्बाननं वन्दे कम्बुगलं कराब्जयुगलं वन्दे ललाटोज्ज्वलम् वन्दे पीतदुकूलमम्बुदनिभं वन्दे जगन्मोहनम् वन्दे कारणमानुषोज्ज्वलतनुं वन्दे सदा राघवम् वन्दे नीलसरोजकोमलरुचिं वन्दे जगद्वन्दितं वन्दे सूर्यकुलाब्धिकौस्तुभमणिं वन्दे सुराराधितम् वन्दे पातकपञ्चकप्रहरणं वन्दे जगत्कारणं वन्दे विंशतिपञ्चतत्त्वरहितं वन्दे सदा राघवम् वन्दे साधकवर्गकल्पकतरुं वन्दे त्रिमूर्त्यात्मकम् वन्दे नादलयान्तरस्थलगतं वन्दे त्रिवर्गात्मकम् वन्दे रागविहीनचित्तसुलभं वन्दे शभानायकं वन्दे पूर्णदयामृतार्णवमहं वन्दे सदा राघवम् वन्दे सात्विकतत्त्वमुद्रिततनुं वन्दे सुधादायकम् वन्दे चारुचतुर्भुजं मणिनिभं वन्दे षडजस्थितम्
शीवलुस्यमट्ययलक्महि ॐ रवस्तोरेत्यथो ॐ रहस्तुरं सर्वपूरदम् सर्वपूरदं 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 सर्वपूरदम् रामं राक्षसमर्दनं रघुपतिं शक्रारिविध्वंसिनं सुग्रीवेप्सितराज्यदं सुरपतेः पुत्रान्तकं शार्ङ्गिनं भक्तानामभयप्रदं भयहरं पापौघविध्वंसिनं सीतासेवितपादपद्मयुगलं रामं भजे श्यामलम् कोटिकोटितुलितं कालाम्बुदश्यामलं कम्बुग्रीवमुदारकौस्तुभधरं कर्णावतं सोत्पलं कस्तूरीतिलकोज्ज्वलं स्मितमुखं चिन्मुद्रयालङ्कृतं सीतालक्ष्मणवायुपुत्रसहितं सिंहासनस्थं भजे खचिते चित्रध्वजालङ्कृते वासे स्वर्णमये दलाष्टललिते पद्मे विमानोत्तमे आसीनं भरतादिसोदरजनैः शाखामृगैः किन्नरैः दिक्पालैर्मुनिपुङ्गवैर्नृपगणैः संसेव्यमानं भजे चन्दनालङ्कृतं कन्दर्पाधिकसुन्दरं घननिभं काकुत्स्थवं शद्ध्वजं कल्याणाम्बरवेष्टितं कमलया युक्तं कलावल्लभं कल्याणाचलकार्मुकप्रियसखं कल्याणरामं भजे सकलवरदं सर्वचैतन्यरूपं नादातीतं कमलनिलयं नादनादान्ततत्त्वं नादातीतं प्रकृतिरहितं रामचन्द्रं भजेऽहम् ताराकारं निखिलनिलयं तत्त्वमस्यादिलक्ष्यम् शब्दावाच्यं त्रिगुणरहितं व्योममङ्गुष्ठमात्रं निर्वाणाख्यं सगुणमगुणव्योमरन्ध्रान्तरस्थं सौषुम्नान्तः प्रणवसहितं रामचन्द्रं भजेऽहम् श्रीरामं भुवनैकसुन्दरतनुं धाराधरश्यामलं राजीवायतलोचनं रघुवरं राकेन्दुबिम्बाननं कोदण्डादिनिजायुधाश्रितभुजैर्भ्रान्तं विदेहात्मजा धीशं भक्तजनावनं रघुवरं श्रीरामचन्द्रं भजे वैदेही सहितं च लक्ष्मणयुतं कैकेयीपुत्रान्वितं सुग्रीवं च विभीषणानिलसुतौ नीलं नलं साङ्गद
श्रीरामकरुणामृतश्लोका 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 नादं नदविनीलचित्तपवनं नादान्तत्वप्रियम् नामाकारविवर्जितं नवघनश्यामाङ्गनादप्रियम् नादाम्भोजमरन्दमत्तविलसद्भृङ्गम् मदान्तस्थितम् नादान्तध्रुवमण्डलाच्चरुचिरं रामं भजे तारकम् नानाभूतहृदब्जपद्मनिलयं नामोज्ज्वलाभूषणं नामस्तोत्रपवित्रितत्रिभुवनं नारायणाष्टाक्षरं नादान्तेन्दुगळत्सुधाप्लुततनुं नानात्मचिन्मात्रकं नानाकोटियुगान्तभानुसदृशं रामं भजे तारकम् वेद्यं वेदगुरुं विरिञ्चि जनकं वेदान्तमूर्तिं स्फुर द्वेदं वेदकलापमूलमहिमाधारान्तकन्दाङ्कुरं वेदशृङ्गसमानशेषशयनं वेदान्तवेद्यात्मकं वेदाराधितपादपङ्कजमहं रामं भजे तारकम् मज्जीवं मदनुग्रहं मदधिपं मद्भावनं मत्सुखं मत्तातं मम सद्गुरुं मम वरं मोहान्धविच्छेदनं मत्पुण्यं मदनेकबान्धवजनं मज्जीवनं मन्निधिं मत्सिद्धिं मम सर्वकर्मसुकृतं रामं भजे तारकम् नित्यं नीरजलोचनं निरुपमं नीवारसुकोपमं निर्भेदानुभवं निरन्तरगुणं नीलङ्गरागोज्ज्वलं निष्पापं निगमागमार्चितपदं नित्यात्मकं निर्मलं निष्पुण्यं निखिलं निरञ्जनपदं रामं भजे तारकम् ध्यायेत्वां हृदयाम्बुजे रघुपतिं विज्ञानदीपाङ्कुरम् हंसोऽहं सपरं परादिमहिमाधारं जगन्मोहनं हस्ताम्भोजगदाब्जचक्रमतुलं पीताम्बरं कौस्तुभं श्रीवत्सं पुरुषोत्तमं मणिनिभं रामं भजे तारकम् सत्यज्ञानमनन्तमच्युतमजं चाव्याकृतं तत्परं कूटस्थादिसमस्तसाक्षिमनघं साक्षात् विराट् तत्पदं वेद्यं विश्वमयं स्वलीनभुवनस्वाराज्यसौख्यप्रदम् पूर्णं पूर्णतरं पुराणपुरुषं रामं भजे तारकम् रामं राक्षसवंशनाशनकरं राकेन्दुबिम्बाननं रक्षोरिं रघुवं सवर्धनकरं रक्ताधरं राघवं राधायात्मनिवासिनं रविनिभं रम्यं रमानायकं रन्ध्रान्तर्गतशेषशायिनमहं
रामं भजे तारकम् उतप्रोत समस्तवस्तुनिचयम् ओंकार बीजाक्षरम् ओंकार प्रकृतिं षडक्षरहितम् रामं भजे तारकम् साकेते नगरे समस्तसुखदेहं येऽहं च कोटिद्युते नक्षत्रग्रहपङ्क्तिलग्नशिखरे चान्तर्यपङ्केरुहे वाल्मीकात्रिपराशरादिमुनिभिः संसेव्यमानं स्थितम् सीतालङ्कृतवामभागमनिशम् रामं भजे तारकम् सीतालङ्कृतवामभागमनिशम् रामं भजे तारकम् नित्यतत्त्वाख्यमन्त्रं भवकुलहरमन्त्रं भूमिजाप्राणमन्त्रं पवनजनुतमन्त्रं पार्वतीमोक्षमन्त्रं पशुपतिनिजमन्त्रं पातु मां राममन्त्रं प्रणवनिलयमन्त्रं प्राणनिर्वाणमन्त्रं प्रकृतिपुरुषमन्त्रं ब्रह्मरुद्रेन्द्रमन्त्रं प्रकटदुरितरागद्वेषनिर्नाशमन्त्रं रघुपतिनिजमन्त्रं राम रामेति मन्त्रं दशरथसुतमन्त्रं दैत्यसंहारमन्त्रं विबुधविनुतमन्त्रं विश्वविख्यातमन्त्रं मुनिगणनुतमन्त्रं मुक्तिमार्गैकमन्त्रं रघुपतिनिजमन्त्रं राम रामेति मन्त्रं संसारसागरभयापहविश्वमन्त्रं साक्षान्मुमुक्षुजनसेवितसिद्धमन्त्रं सारङ्गहस्तमुखहस्तनिवासमन्त्रं
जन्मसाफल्यमन्त्रम् जननमरणभेदक्लेशविच्छेदमन्त्रम् सकलनिगममन्त्रम् सर्वशास्त्रैकमन्त्रम् रघुपतिनिजमन्त्रम् राम रामेति मन्त्रम् जगति विशदमन्त्रम् जानकी प्राणमन्त्रम् विबुधविनुतमन्त्रम् विश्वविख्यातमन्त्रम् दशरथसुतमन्त्रम् दैत्यसंहारमन्त्रम् रघुपतिनिजमन्त्रम् राम रामेति मन्त्रम् ब्रह्मादियोगिमुनिपूजितसिद्धमन्त्रम् दारिद्र्यदुःखभवरोगविनाशमन्त्रम् संसारसागरसमुत्तरणैकमन्त्रम् वन्दे महाभयहरम् रघुराममन्त्रम् शत्रुच्छेदैकमन्त्रं सरसमुपनिषद्वाक्यसम्पूज्यमन्त्रम् संसारोत्तारमन्त्रम् समुचितसमये सङ्गनिर्याणमन्त्रम् सर्वैश्वर्यैकमन्त्रम् व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम् जिह्वे श्रीराममन्त्रम् जप जप सफलं जन्मसाफल्यमन्त्रम् नित्यं श्रीराममन्त्रं निरुपममधिकम् नीतिसुज्ञानमन्त्रं सत्यं श्रीराममन्त्रम् सत्यं श्रीराममन्त्रं सदमलहृदये सर्वदारोग्यमन्त्रम् स्तुत्यं श्रीराममन्त्रं सुललितसुमनस्सौख्यसौभाग्यमन्त्रम् पथ्यं श्रीराममन्त्रं पवनजवरदं पातु श्रीरामकरुणामृतश्लोकाः रामं रक्तसरोरुहाक्षममलं लङ्काधिनाथान्तकम् कौसल्यानयनोत्सुकं रघुवरं नागेन्द्रतलस्थितं वैदेहीकुचकुम्भकुङ्कुमरजोलं कारहारं हरिं हरिं मायामानुषविग्रहं रघुपतिं सीतासमेतं भजे रामं राक्षसमर्दनं रघुवरं दैतेयभिध्वंसिनं
सुग्रीवेप्सितराजदं सुरपतेर्भीत्यन्तकशार्गिणम् भक्तानामभयप्रदं भयहरं पापौघविध्वंसिनम् सामीरिस्तुतपादपद्मयुगळं सीतासमेतं भजे। सती मुक्तिं गतायन्मः पुण्यं पातकनाशनं त्रिजगतां भाति स्मृतं पावनम् स्मृत्वा राघवमप्रमेयममलं पूर्णेन्दुमन्दस्मितं तं रामं सरसीरुहाक्षममलं सीतासमेतं भजे। सत्के यूरहारान्वितम् दिव्यश्रीमणिकुण्डलोज्ज्वलमहाभूषा सहस्रान्वितम् वीरश्रीरघुपुङ्गवं गुणनिधिं सीतासमेतं भजे। वैदेही कुचमण्डलोपरिलसन्माणिक्यहारावळी कोमलरुचिं नीलोत्पलश्यामलम् कन्दर्पायुतकोटिसुन्दरतनुं पूर्णेन्दुबिम्बाननम् कौसल्याकुलभूषणं रघुपतिं सीतासमेतं भजे। स्वर्णस्तम्भसहस्रषोडशयुते मन्दारमूलाश्रिते नानारत्नविचित्रनिर्मलमहासिंहासने संस्थितम् सीतालक्ष्मणसेवितं रघुपतिं सीतासमेतं भजे। कस्तूरीतिलकं कपीन्द्रहरणं मुखाब्जमधुपं कलयाणसम्पन्निधिम् कौसल्यानयनोत्सुकं कपिवरत्राणं महापौरुषम् कौमारप्रियमर्ककोटिसदृशं सीतासमेतं भजे। विद्युत्कोटिदिवाकरद्युतिनिभं श्रीकौस्तुभालङ्कृतम् योगीन्द्रैः सनकादिभिः परिवृतं कैलासनाथप्रियम् मुक्तारत्नकिरीटकुण्डलधरं ग्रैवेयहारान्वितम् वैदेही कुचसन्निवासमनिशं सीतासमेतं भजे। मेघश्यामलमम्बुजातनयनं
कौस्तुभविराजितं सुवदनं शोणाङ्ग्रिपं केरुहम् नानारत्नविचित्रभूषणयुतं कोदण्डबाणाङ्कितम् त्रैलोक्या हि प्रतिमानसुन्दरतनुं सीतासमेतं भजे। प्रातः स्मरामि रघुनाथमुखारविन्दं मन्दस्मितं मधुरभाषि विशालफालं कर्णावलं विचलकुण्डलगण्डभागं कर्णान्तदीर्घनयनं नयनाभिरामम् प्रातर्भजामि रघुनाथकरारविन्दम् रक्षोगणाय भयदं वरदं निजेभ्यः यद्राजसंसदि विभिद्य महेशचापम् सीताकरग्रहणमङ्गलमापसद्यः प्रातर्नमामि रघुनाथपदारविन्दम् पद्माङ्कुशादिशुभरेखशुभावहं च योगीन्द्रमानसमधुरतसेव्यमानम् शापापहं सपदि गौतमधर्मपत्न्यः प्रातर्वदामि वचसा रघुनाथना वाग्दोषहारि सकलं कलुषं निहन्तृ यत्पार्वती स्वपतिना सह भोक्तुकामा प्रीत्या सहस्रहरिनामसमं जजाप प्रातःश्रये श्रुतिनुतं रघुनाथमूर्तिम् नीलाम्बुदोत्पलसितेतररत्ननीला आमुक्तमौक्तिकविशेषविभूषणाद्या ध्येयां समस्तमुनिभिर्निजवृत्त्यमुख्यैः जयतु जयतु रामो जानकीवल्लभोऽयम् जयतु जयतु रामश्चन्द्रचूडार्चिताङ्घ्रिः जयतु जयतु वाणीनाथनाथः परात्मा जयतु जयतु रामो ननाथनाथः कृपालुः वदतु वदतु वाणी राम रामेति नित्यम् जयतु जयतु चित्तं रामपादारविन्दम्
सर्वेषु इति श्रीरामकर्णामृतम्।